ॐ श्रीमते रामानुजाय नमः श्रीगोदाचतुश्श्लोकी नित्या भूषा निगमशिरसां निस्समुत्तुङ्गवार्ता कान्तो यस्या कामुको कामुकोमाल्यरत्नैः सूक्त्या यस्या श्रुतिसुभगह्या सुप्रभाता दरित्री तैषा देवी सकलजननी सिञ्चितान् मां पपाङ्गहै माता चेत्तुलसीपिता चे यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखरप्रियतमा श्रीरङ्गधामा यदि ज्ञातारस्तनयास्त्वदुक्तिसरसस्तन्येन संवर्तिता गोदादेवि कथं श्रीरसी कल्पदौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मना प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणम् सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तु आकूतस्य परिष्क्रियामनुपमा मासेचनं चक्षुषो आनन्दस्य परम्परामनुगुणामा रामशैलेशितुः तद्धोर्मध्यकिरीटकोटिघटितसोच्चिष्टकस्तूरिका माल्यामोदसमेदितात्मविभवां गोदामुदारां स्तु महा सोच्चिष्टमालिकाबन्धरजिष्णवे विष्णुचित्ततनुजायै गोदायै किञ्चन त्राणबद्धकङ्कणपाणये विष्णुचित्ततनुजायै गोदायै नित्यमङ्गलम् श्रीआण्डाल् दिव्यतिरुवडिगळे शरणम्